ततो हतान् राक्षसपुङ्गवांस्तान् देवान्तकादित्रिशिरोतिकायान् रक्षो गणास्तत्र चावशिष्टाः ते रावणाय त्वरितं शशंसुः। ततो हतान् राक्षसपुङ्गवांस्तान् देवान्तकादित्रिशिरोतिकायान् रक्षो गणास्तत्र चावशिष्टाः ते रावणाय त्वरितं शशंसुः। ततो हतांस्तान् सहसा निशम्य राजा मुमोहाश्रुपरिप्लुताक्षः पुत्रक्षयं भ्रातृवधं च घोरं विचिन्त्य राजा विपुलं प्रदध्यौ। ततस्तु राजानमुदीक्ष्य दीनं शोकार्णवे सम्परिपुप्लवानं रथर्षभो राक्षसराजसूनुं तमिन्द्रजिद्वाक्यमिदं बभाषे। न तातमोहं प्रतिगन्तुमर्हसि यतेन्द्रजिज्जीवति राक्षसेन्द्र मद्बाणनिर्भिन्नविकीर्णदेहाः प्राणैर्वियुक्ताः समरे पतन्ति। नेन्द्रारिबाणाभिहतो हि कश्चित् प्राणान् समर्थः समरेऽभिपातुं पश्याद्य रामं सह लक्ष्मणेन मद्बाणनिर्भिन्नविकीर्णदेहम्। गतायुषं भूमितले शयानं शितैः शरैराचितसर्वगात्रम् इमां प्रतिज्ञां शृणु शक्रशत्रोः सुनिश्चितां पौरुषदैवयुक्ताम्। अद्यैव रामं सह लक्ष्मणेन सन्तर्पयिष्यामि शरैरमोघैः अद्येन्द्रवैवस्वत विष्णुमित्रः साध्याश्विवैश्वानरचन्द्रसूर्याः। द्रक्ष्यन्तु मे विक्रममप्रमेयं विष्णोरिवोग्रं बलियज्ञवाटे। स एवमुक्त्वा त्रिदिशेन्द्रशत्रुः आपृच्छ राजानमदीनसत्त्वः समारुरोहानिलतुल्यवेगं रथं खरश्रेष्ठसमाधियुक्तं। तमास्ताय महातेजा रथं खरिरतोपमं जगाम सहसा तत्र यत्र युद्धमरिन्दमः। तं प्रस्थितं महात्मानम् अनुजग्मुर्महाबलाः संहर्षमाणा बहवो धनुः प्रवरपाणयः। गजस्कन्धगताः केचित् केचित् प्रवरवाजिभिः व्याघ्रवृश्चिकमार्जारैः खरोष्ट्रैश्च भुजङ्गमैः वराहैश्वापदैः सिंहैः जम्बुकैः पर्वतोपमैः शशहंसमयूरैश्च राक्षसा भीमविक्रमाः। प्रासमुद्गरनिस्त्रिंशत् परश्वधगदाधराः सशङ्खनिनदैः पूर्णैः बेरीणां चापि निस्वनैः जगामतदिशेन्द्रारिः स्तूयमानो निशाचरैः सशङ्खशशिवर्णेन छत्रेण रिपुसूदनः। रराजप्रतिपूर्णेन नभश्चन्द्रमसा यथा अवीज्यत ततो वीरो हैमैः हेमविभूषितैः चारुचामरमुख्यैश्च मुख्यत्सर्वधनुष्मताम्। स तु दृष्ट्वा विनिर्यान्तं बलेन महतावृतं राक्षसाधिपतिः श्रीमान् रावणः पुत्रमब्रवीत्। त्वमप्रतिरतः पुत्रं त्वया वै वासवो जितः किं पुनर्मानुषं दृश्यं निघनिष्यसि राघवम्। ततोक्तो राक्षसेन्द्रेण
प्रत्यगृह्णान् महाशिषः ततस्त्विन्द्रजितालङ्का सूर्यप्रतिमतेजसा रराजा प्रतिवीरेण जौरिवार्केण भास्वता स सम्प्राप्य महातेजा युद्धभूमिमरिन्दमः स्थापयामास रक्षांसि रथं प्रति समन्ततः ततस्तोतभोक्तारं हुतभुक्सदृशप्रभः जुकावराक्षसश्रेष्ठो मन्त्रवद्विधिवत्तदा सह विर्लाजसंस्कारैः माल्यगन्धपुरस्कृतैः जुह्वे पावकं दीप्तं राक्षसेन्द्रः प्रतापवान् शस्त्राणि शरपत्राणि समिधोता विभीतकाः लोहितानि च वासांसि स्रुवं कार्ष्णायसं तथा स तत्राग्निं समास्तीर्य शरपत्रैः सतोमरैः छागस्य कृष्णवर्णस्य गलं जग्राह जीवतः सकृदेव समिद्धस्य विधूमस्य महार्चिषः बभूवुस्तानि लिङ्गानि विजयं यान्यदर्शयन् प्रदक्षिणावर्तशिखः तप्तकाञ्चनभूषणः हविस्तत्प्रतिजग्राह पावकः स्वयमुत्थितः सोऽस्त्रमाहारयामास ब्राह्ममिन्द्रजपुस्तदा धनुश्चात्मरथं चैव सर्वं तत्राभ्यमन्त्रयत् तस्मिन्नाहूयमानेऽस्त्रे हूयमाने च पावके सार्कगृहेन्दुनक्षत्रं वितत्रासनभस्थलम् स पावकं पावकदीप्ततेजां हुत्वा महेन्द्रप्रतिमप्रभावः स चापबाणासि रथाश्वसूतः केन्थर्ददेत्मानमचिन्त्य रूपः ततो हयरथाकीर्णं पताकाध्वजशोभितं निर्ययौ राक्षसबलं नर्दमानं युयुत्सया ते शरैर्बहुभिः शस्त्रैः तीक्ष्णवेगैरलङ्कृतैः तोमरैरङ्कुशैश्चापि वानरान् जग्मुराहवे रावणस्तु ततः क्रुद्धः तान्निरीक्ष्य निशाचरान् हृष्टा बहवन्तो युध्यन्तो वानराणां जिगांसया ततस्ते राक्षसाः सर्वे नर्दन्तो जयकाङ्क्षिणः अभ्यभर्षन् ततो घोरान् वानरान् शरवृष्टिभिः स तु नालीकनाराचैः गदाभिः मुसलैरपि रक्षोभिः संवृतः सङ्ख्ये वानरान् विचकर्तः ते वध्यमानाः समरे वानराः पादपायुधाः अभ्यद्रवन्तः सहिता रावणीं रणकर्कशम् इन्द्रजित्तु ततः क्रुद्धो महातेजा महाबलः वानराणां शरीराणि व्यधमद्रावणात्मजः शरैणैकेन च हरेन् नवपञ्च च सप्त च चिच्छेदसमरे क्रुद्धो राक्षसान् सम्प्रहर्षयन् सशरैः सूर्यसङ्काशैः शातकुम्भविभूषितैः वानरान् समरे वीरः प्रममाथा सुदुर्जयः ते भिन्नगात्राः समरे वानराः शरपीडिताः पेतुर्मथितसङ्कल्पाः सुरैरिव महासुराः तं तपन्तमिवादित्यं घोरैर्बाणगभस्तिभिः अभ्यधावन्तः संक्रुद्धाः संयुगे वानरर्षभाः
ततस्तु वानराः सर्वे भिन्नदेहा विचेतसः व्यथिता विद्रवन्ति स्म रुधिरेण समुक्षिताः। रामस्यार्थे पराक्रम्य वानरास्त्यक्तजीविताः नर्दन्तस्ते विवृत्तास्तु समरे स्वशिलायुधाः। ते द्रुमैः पर्वताग्रैश्च शिलाभिश्च प्लवङ्गमाः अभ्यवर्षन्त समरे रावणीं पर्यवस्थिताः। तद्रुमाणां शिलानां च वर्षं प्राणहरं महत् व्यपोहत महातेजां रावणिः समितिञ्जयः। ततः पावकसङ्काशैः शरैराशीविशोपमैः वानराणां मनीकानि बिभेद समरे प्रभुः। 18 शरैस्तीक्ष्णैः स विद्वा गन्धमादनं विव्याधनवभिश्चैव नलं दूरादवस्थितम्। सप्तभिस्तु महावीर्यो मैन्दं मर्मविदारणैः पञ्चभिर्विशिखैश्चैव गजं विव्याधसंयुगे। जाम्बवन्तं तु ददभे नीलं 30 च सुग्रीववृषभं चैव सोऽङ्गदं द्विविधं तथा। घोरैर्दत्तवरैस्तीक्ष्णैः निष्प्राणान्नकरोत्तदा अन्यानपि तथा मुख्यान् वानरान् बहुभिश्चरैः। अर्धयामास संक्रुद्धः कालाग्निरिव मूर्छितः स्वशरैः सोऽर्यसङ्काशैः सुमुक्तैः शीघ्रगामिभिः। वानराणां मनीकानि निर्ममन्थ महारणे आकुलां वानरीं सेनां शरजालेन मोहिताम्। हृष्टः सपरया प्रीत्या ददर्श क्षतजोक्षितां पुनरेव महातेजा राक्षसेन्द्रात्मजो बली। संसृज्य बाणवर्षं च शस्त्रवर्षं च दारुणं ममर्द वानरानीकम् इन्द्रजित्त्वरितो बली। स्वसैन्यमुत्सृज्य समेत्य तूर्णं महारणे वानरवाहिनीषु अदृश्यमानः शरजालमुग्रं बवर्ष नीलाम्बुधरो युथाम्बु। ते शक्रजिद्बाणविशीर्णदेकां मायाहता विस्फरमुन्नदन्तः रणे निपेतुर्हरयोद्रिकल्पा यथेन्द्रवज्राभिहता नगेन्द्राः। ते केवलं सन्ददृशुः श्वेताग्रान् बाणान् रणे वानरवाहिनीषु मायानि गूढं तु सुरेन्द्रशत्रुं न चावृतं राक्षसमभ्यपश्यन्। ततः सरक्षोधिपतिर्महात्मा सर्वादिशो बाणगणैः प्रच्छादयामास रविप्रकाशैः विषादयामास च वानरेन्द्रान्। सशूलनिस्त्रिंश परश्वदानि व्याविध्य दीप्तानलसन्निभानि सविस्फुलिङ्गोज्ज्वलपावकानि बवर्षतेभ्रं प्लवगेन्द्रसैन्यैः। ततोज्ज्वलनसङ्काशैः शितैः वानरयूथपाः ताडिताः शक्रजद्बाणैः प्रफुल्ला इव किंशुकाः। तेऽन्योन्यमभिसर्पन्तो निनदन्तश्च विस्फरं राक्षसेन्द्रास्त्रनिर्भिन्ना निपेतुर्वानरर्षभाः। उदीक्ष्यमाणा गगनं केचिन्नेत्रेषु ताडिताः शरैर्विविशुरन्योन्यं पेतुश्च जगतीतले। हनुमन्तं च सुग्रीवम् अङ्गदं गन्धमादनं
जाम्बुवन्तं सुषेणं च वेगदर्शिनमेव च मयिन्दं च द्विविधं नीलं गवाक्षं गजगोमुखौ केसरीं हरिलोमानं विद्युद्दंष्ट्रं च वानरं सूर्याननं ज्योतिमुखं तथा दधिमुखं हरिं पावकाक्षं नलं चैव कुमुदं चैव वानरं प्रासैः शूलैश्चितैर्बाणैः इन्द्रजित् मन्त्रसंहितैः बिव्याधरिषार्दूलान् सर्वांस्तान् राक्षसोत्तमः स वै गदाभिर्हरियूतमुख्याः निभ्यद्य बाणैस्तपनीयपुङ्खैः पवर्षरामं शरवृष्टिजालैः स लक्ष्मणं भास्कररश्मिकल्पैः स बाणवर्षैरभिवर्ष्यमाणो धारान्निपातान्निवमानचिन्त्या समीक्ष्यमाणः परमाद्भुतश्रीरामस्तदा लक्ष्मणमित्युवाच असौ पुनर्लक्ष्मणराक्षसेन्द्रो ब्रह्मास्त्रमाश्रित्य सुरेन्द्रशत्रुः निपातयित्वा हरिसैन्यमुग्रम् अस्मान् शरैरर्दयति प्रसक्तः स्वयंभुवा दत्तवरो महात्मा समाहितोऽन्तर्हितभीमकायः कथन्नु शक्यो युधिराष्टदेको निहन्तुमद्येन्द्रजिदुद्यतास्त्रः मन्ये स्वयंभूर्भगवानचिन्त्यो यस्यैतदस्त्रं प्रभवश्च योऽस्य बाणावपातां त्वमिहाद्य धीमन् मया सह व्यग्रमनः सहस्वा प्रच्छादयत्येष हि राक्षसेन्द्रः सर्वादिशः सायकवृष्टिजालैः एतच्च सर्वं पतिताग्र्यशूरं न भ्राजते वानरराजसैन्यम् आवान्तु दृष्ट्वा पतितौ विसंज्ञौ निवृत्तयुद्धौ गतरोषहर्षौ ध्रुवं प्रवेक्ष्यत्यमरारिवासम् असौ समादाय रणाग्रलक्ष्मीं ततस्तुताविन्द्रजिदस्त्रजालैः बभूवतोस्तत्र तथा विशस्तौ स चापि तौ तत्र विषादयित्वा ननादहर्षाद्युधिराक्षसेन्द्रः स तत्तदा वानरसैन्यमेवं रामं च सङ्ख्ये सह लक्ष्मणेन विषादयित्वा सहसा विवेश पुरीं दशग्रीवभुजाभिगुप्तां स तत्तदा वानरसैन्यमेवं रामं च सङ्ख्ये सह लक्ष्मणेन विषादयित्वा सहसा विवेश पुरीं दशग्रीवभुजाभिगुप्ताम् इति श्रीमद् रामायणे युद्धकाण्डे 370तमः सर्गः। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।